सप्तास्यासीराज्यम् ग्रीष्मयत्नशरद्भिः सप्तास्यासङ्गणितयः त्रिसप्तस्सविधकृताः देवायज्ञं तन्वानाः अवग्नं पुरुषं वधु तं यज्ञन्वरेः प्रोक्षन् पुरुषं जातमक्षतः तेन देवाजगन्ध साध्यासयच्चये तस्मात् यज्ञात् सद्भवतः त्वजस्सावानि यज्ञरे चन्दागुंसयज्ञरे तस्मात् ज्ञाता अजावयः यत्पुरुषं यदुः प्रदिधाव्यकल्पयन् मुखं किमश्च गौबाहुः कापूरो बाधावश्चेदे ब्राह्मणोऽस्य मुखमासेतु बाहोराजन्यकृतः भूरोदरश्च यद्वैश्यः पत्यागं सूत्रो अजायत चन्द्रमा मनसो जातः चक्षुस्तूर्यो अजायत मुखारन्ध्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽद्यं समवर्तत पद्भ्यां भूमिद्धितस्तोत्रादु तदा लोकान् कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वाणे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा अभिमुखण्यतास्ते दाता पुरस्ताद्यमुदाजहार चक्रप्रविद्वान् मृगिरश्च दस्रः त्वमेवं विद्वानं हृदय भवति नान्यत्वं धनयनाय विद्यते यज्ञेन यज्ञमहितं तदैवाः स्थानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतः पृथक्ये रसाश्च विश्वकर्मणस्तवर्तधाति तस्य त्वत्ताविदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्परस्तात् त्वमेवं विद्वानं कृत इह भवति नान्यत्वं धनविद्यते यनाय प्रजावरश्च प्रतिगर्भेरन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनन्मो मरीचीनां पदविश्चन्ति देवतः यो देवेभ्यो आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये स्वचन्द्रां मञ्जनगिन्दः देव अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देव असन्मते ईश्वरे लक्ष्मीश्च वद्यो अहोरात्रे वार्ष्वे नक्षत्राणि रूपम् अस्मिनो व्याप्तम् इष्टं मनिषाणाम् अहं मनिषाणाम् सर्वं मनिषाणाम् जायते वसे सप्तजा तश्चन्यारापणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेत्यः भोर्ध्वं जिगातु वेषजम् शन्नो अस्मत्यपदे शं चतुष्पदे ॐ शान्तिः श्रीरङ्गनाथस्वामिने नमः पञ्चामृताभिषेकं समर्पयामि श्रीगन्धस्नानं समर्पयामि गन्धद्वारान्तराशिषा नित्यवष्टाङ्गरेशिने श्रीं प्रबोधाः रामिनोपयेस्यं श्रीदेवी भूदेवी श्रीरङ्गनायकी गोदाधमेता श्रीरङ्गनाथस्वामि परब्रह्मणे नमः दिव्यः श्रीचन्दनं समर्पयामि परिमलगन्धान् धारयामि आयने देवायने भवपारोहं दर्शनेः तदाश्चन्दनेकानि धौतश्चक्रहारे श्रीदेवी भूदेवी श्रीरङ्गनायकी गोदाधमेता श्रीरङ्गनाथ परब्रह्मणे नमो नमः पंचामृतस्नानं स्नानान्तरशुद्धाग्नयां समर्पयामि ओम विलासपादाप्रवीदाय श्रीयां भवतिन्दीरः कवयवन्दयन्ति स्वादीवनधारयन्तः श्रीमृदालय श्रीरङ्गनाथस्वामि परब्रह्मणे नमः दिव्यः श्रीचन्दनं समर्पयामि परिमलगन्धान् धारयामि श्रीमृदालय श्रीरङ्गनाथस्वामि परब्रह्मणे नमः नारायणायेति पृष्ठात् ओम विद्येगाक्षरं नमः द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतत् नारायणस्याष्टाक्षरं स्वयं ब्रह्मणे
नमः यज्ञोमेन समर्पयामि दिव्यहस्ते तन्त्रं समर्पयामि पुष्पाणि समर्पयामि पुष्पैश्च पूजयामि श्रीगुणामेन श्रीरङ्गनाथ स्वामी नमः पुष्पाणि समर्पयामि पुष्पैश्च पूजयामि श्रीरङ्गनाथ परब्रह्मणे नमो नमः यस्यावेदं परमं पवित्रं प्रजापतिर्यत्सावं भवत्पादो आयुष्यमग्निं प्रथमं चतुर्थं यज्ञोवेदं परमस्तुतेजः यज्ञोवेदं समर्पयामि गन्धद्वारां पुरादृढां नित्यभक्ताङ्गरेशनेन ईश्वरेकं सर्वभूतानां काम्योपये श्रीगुणामेन श्रीरङ्गनाथ स्वामी नमः दिव्यहस्ते तन्त्रं समर्पयामि पुष्पाणि समर्पयामि आये देवाय दोर्वारोहं कृष्णेः नदाश्चन्द्राय ओम श्रीरङ्गनाथाय नमः ओम देवेशाय नमः ओम श्रीरङ्गवल्लभञ्जकाय नमः ओम श्रीरङ्गजिगृहाय नमः ओम श्रीनिवासवजान्तराय नमः इन्द्रणीलोत्तरस्याय नमः ओम मण्डलीकलेक्षणाय नमः ओम श्रीरत्नाञ्जनाय नमः ओम हरणे नमः ओम वरवारणे नमः ओम हराय नमः ओम वेदान्तराय नमः ओम देवाय नमः ओम नारायणाय नमः ओम हरये नमः ओम भौरियाय नमः ओम सुमनस्ताय नमः ओम भगवते नमः ओम वासुदेवाय नमः ओम प्रभावनाय नमः ओम गंधर्वकुलावण्याय नमः ओम कस्तूरीधरगोत्राय नमः ओम शंकरग्रहणारत्नासरक्षितपूजाय नमः श्रीमत्सुंदरयामात्रनाराय नमः ओम देवयामणे नमः ओम लक्ष्मीवल्लभाय नमः ओम तेजशान्तये नमः ओम सर्वधर्मप्रदानाय नमः ओम ईशानाय नमः ओम सावगानप्रियोत्सवाय नमः ओम अमृतत्वप्रदाय नमः नित्याय नमः सर्वोत्तमे नमः आनन्दमाय नमः ओम भद्रकुङ्कुमार्चश्रीमूर्ते नमः ओम चित्तरञ्जकाय नमः ओम सर्वकर्णसम्पन्नाय नमः ओम शान्तात्रे नमः ओम तीर्थनायकाय नमः ओम श्रीरङ्गनायकीशानाय नमः ओम विद्यमूर्ते नमः ओम हिरण्मयाय नमः ओम प्रणवाकारनाय नमः प्रणवार्थप्रकाशाय नमः ओम गोधाप्राणेश्वराय नमः कृष्णाय नमः ओम जगन्नाथाय नमः ओम जयप्रदाय नमः ओम नीलावरप्रदाय नमः नित्यमङ्गलदायकाय नमः ओम गन्धस्तम्भद्वयोल्लासगायत्रे रूपमण्डलाय नमः ओम रुद्रवर्गशरण्याय नमः ओम भगवत्यप्रसादकाय नमः वेदशृङ्गप्रणास्ताय नमः याग्रासुरनिशूदनाय नमः गरुड अनन्तसेदेशगिरिवक्त्रादिसेविताय नमः शङ्करप्रियहस्ताय नमः श्यामणे नमः सुधर्मणि सुधीरण्यप्रदात्रे नमः मधुगादिने नमः कृष्णाख्यात्मवीराहन्तदेशगत्वप्रदाय नमः वरहात्रिनाथाय नमः पवित्राय नमः त्रिविक्रमाय नमः महते नमः श्रीरङ्गनाथाय नमः श्रीवेङ्कटेशाय नमः शेषाद्रिनाथाय नमः ओम विष्णवे नमः सरञ्जनगिरीशाय नमः विषाद्रिपये नमः नीलरुद्रकेशाय नमः सरस्वामी तटेश्वरे नमः कुमारागवदेव्याय नमः वज्रविभ्रयाय नमः सुवत्सलासंयत्रेण्यावतिवराय नमः रामाय नमः पद्मनाभाय नमः सदायुक्ताय नमः चक्रवैकुण्ठलोकाय नमः गिरिकुञ्जविहारिणे नमः हरिचन्द्रगोत्रेन्द्रस्वामिने नमः शङ्करानन्दनेत्राब्धिजयाय नमः वसुपरित्राते नमः कृष्णाय नमः आप्तिकन्यावरिभक्तवक्षसे नमः वेङ्कटाय नमः शनकादिमहायोगि